ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अथ शम्बती सूक्तम्। ॐ शन्न इन्द्राग्नि भवतामवोभिश्शन्न इन्द्रावरुणा रातहोव्या शमिन्द्रा सोमा सुविता यशंयोश्शन्न इन्द्रा पूषणा वाजसातौ शन्नो भगशमुनशंसो अस्तु शन्नः पुरन्धिशमु सन्तु राजाः शन्नः सत्यस्य सुजमस्य शंसश्शन्नो अर्यमा पुरुजातो अस्तु शन्नो धाता शमुधर्ता नो अस्तु शन्न उरुचि भवतु स्वधाभिः शम्रोदसी बृहती शन्नो अदृश्यन्नो देवानां सुहवानि सन्तु शन्नो अग्निर्ज्योतिरनीको अस्तु शन्नो मित्रावरुणावश्विनाशम् शन्नः सुकृतां सुकृतानि सन्तु शन्न इषिरो अभिवातु वाताः शन्नो द्यावा पृथिवी पूर्वहूतौ शमन्तरिक्षं दृशये नो अस्तु शन्न ओषधीर्वनिनो भवन्तु शन्नो रजसस्पतिरस्तु जिष्णुः शन्न इन्द्रो वसुभिर्देवो अस्तु शमादित्येभिर्वरुणः सुशंसाः शन्नो रुद्रो रुद्रेभिर्जलाशन्नस्त्वष्टाग्नाभिरिह शृणोतु शन्नः सोमो भवतु ब्रह्मशन्नः शन्नो ग्रावाणः शमु सन्तु यज्ञाः शन्नस्वरूणां मितजो भवन्तु शन्नः प्रस्वा अश्रं वस्तु वेदीः शन्नः सूर्य उरुचक्षा उदेतु शन्नश्चतस्रः प्रदिशो भवन्तु शन्नः पर्वता ध्रुवजो भवन्तु शन्नः सिन्धवश्रमु सन्त्वापाः शन्नो अदितिर्भवतु व्रतेभिः शन्नो भवन्तु मरुतस्वर्काः शन्नो विष्णुः शमु पूषानो अस्तु शन्नो भवित्रं शंवस्तु वायुः शन्नो देवः सवितात्राजमानः शन्नो भवन्तूषसो विभातीः शन्नः पर्जन्यो भवतु प्रजाभ्यः शन्नः क्षेत्रस्य पतिरस्तु शम्भुः शन्नो देवा विश्वदेवा भवन्तु शंसरस्वती सहधीभिरस्तु शमभिशाचः शमुरातिशाचः शन्नो दिव्याः पार्थिवाः शन्नो अप्याः शन्नः सत्यस्य पतजो भवन्तु शन्नो अर्वन्तः शमु सन्तु गावः शन्नरुभवः सुकृतः सुहस्ताः शन्नो भवन्तु पितरो हवेषु शन्नो अज एकपाद्देवो अस्तु शन्नो हिर्बुध्न्या अश्रं समुद्रः शन्नो अपान्नपात्पेरुरस्तु शन्नः पृष्णिर्भवतु देवगोपा आदित्या रुद्रावसवो दुषन्तेदं ब्रह्मक्रियमाणन्नवीयः शृण्वन्तु नो दिव्याः पार्थिवासो गोजाता उतये यज्ञियासः ये देवाना यज्ञिजा यज्ञिजानां मनोर्यजत्रा अमृता ऋतज्ञाः तेनो रासन्ता मुरुगाय मद्यजूजं पात स्वस्तिभिः सदा नः शम्बतीः पारयन्त्येते तं पृच्छन्ति वचो जुजा
अभ्यारन्तै यमाकेतुय एवेदमिति ब्रवन् भासाकेतुं परिसृतं भारतीर्ब्रह्मवर्धनीः सञ्जानानामहीमाताय एवेदमिति ब्रवत् इन्द्रस्तं किं विभुं प्रभुं भानुनेजं सरस्वती येन सूर्यमरोच यद्येनेमे रोदसी उभे जुषस्वाग्ने अङ्गिरः काण्वं मेध्यातिथिं मा त्वा सोमस्य परबृहत्सुतस्य मधुमत्तमः त्वमग्ने अङ्गिरशोचस्वदेववीतमः आशन्तमशन्तमाभिरभिष्टिभिश्शान्तिस्वस्तिमकुर्वता शन्नः कनिक्रदद्देवः पर्जन्यो अभिवर्षतु शन्नो द्यावा पृथिवीशं प्रजाभ्यः शन्न एधि द्विपदे शञ्चतुष्पदे हरिः ॐ।